मस्तु जियोस्तु नित्यमार्गमस्तु सर्वेषां पुष्यस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु शुभमस्तु अभिवृद्धिरस्तु कुल गोत्र धन सदास्तु श्री सद्धर्म बल आयु आरोग्य ऐसा वृद्धिरस्तु सदास्तु। ओम ह्रीं अरहं नमो संपूर्ण कल्याण मंगल रूप खुशांस भवतु। ओम नमो अर्हते भगवते श्रीमते प्रतीक्षणास्य दोषकर्मसाय दिव्य तेज मूर्ति नमः श्री शांतिनाथाय शांतिकराय सर्वपापनाशनाय सर्वविघ्न विनाशनाय सर्वरोगापमृत्यु विनाशनाय सर्वपरकछदोग विनाशनाय सर्वक्षामाडामर विनाशनाय। ओम हरां ह्रीं ह्रूं ह्रौं ह्रां नमः। सर्वदेशश्चतुर्भिसंगस्ते तथैव शान्तिकर्ता श्रीमान श्रेष्ठी गौरव कुमार जी रजनी जी मीरू जैन समस्त परिवारस्य श्री अभिषेक पारस जी समस्त परिवारस्य रिंकी जी सविता जी संकल्प जैन समस्त परिवारस्य संस्थानम अभयदानम ज्ञानदानम गुरुकुल समस्त परिवारस्य सर्व शांतिं कुरु कुरु तुष्टिं कुरु कुरु।